श्रीमद्भागवतमहापुराणं द्वितीयस्कन्धः अथ नवमोऽध्यायः ஒன்பதாவது அத்தியாயம் பகவான் பிரம்மதேவருக்கு உபதேசித்த சதுஷ்லோகி பாகவதம். ஸ்ரீ சுகமுவாச்ச ஆத்மமாயாமிருதே ராஜன் பரஸ்யானுபவாத்மனः ந கட்டேதார்த்தசம்பந்தः स्वप्नद्रष्टुरिवाञ्जसा बहुरूपैवा भाति मायया बहुरूपया रममानो गुणेश्वस्या ममाहमिति मन्यते यर्हि वावमहिं निस्वे परस्मिन् कालमाययोः रमेत गतसम्मोहस्त्यक्त्वोदास्ते तदोभयम् आत्मतत्त्वविशुद्ध्यर्थं यदाह भगवानृतं ब्रह्मणे दर्शयन् रूपम् अव्यलीकव्रतादृतः स आदिदेवो जगतां परो गुरुः स्वधिष्ण्यमास्थाय सिसृक्षयैक्षत तां नाध्यगच्छदृशमत्र सम्मतां प्रपञ्चनिर्माणविधेर्यया भवेत् सचिन्तयन् द्वयक्षरमेकतां भस्युपाशृणोद्विर्गतितं वचो विभुः स्पर्शेषु यत्षोडशमेकविंशं निष्किञ्चनानां नृपयद्धनं विदुः निशम्य तद्वक्तृ दिशो विलोक्य तत्रान्यदपश्यमानः स्वधिष्ण्यमास्थाय विमृश्य तद्धितं तपस्युपादिष्ट इवादधे मनः दिव्यं सहस्राब्दममोघदर्शनो चितानिलात्मा विजितो भयेन्द्रियः अतप्यतस्माखिललोकतापनम् तपस्तपीयां तपतां समाहितः तस्मै स्वलोकं भगवान् सभाजितः सन्दर्शयामास परं न यत्परं व्यपेतसङ्क्लेशविमोहसाध्वसं स्वदृष्टवद्भिर्विबुधैरभिष्टुतं प्रवर्तते यत्र रजस्तमस्तयोः सत्वं च मिश्रं न च कालविक्रमः न यत्र माया किमुता परे हरेः अनुव्रता यत्र सुरासुरार्चिताः श्यामावधाताशतपत्रलोचनाः पिशङ्गवस्त्रासुरुचः सुपेशसः सर्वे चतुर्बाहव उन्मिषन्मणिः प्रवेकनिष्काभरणा सुवर्चसः प्रवालवैढूर्यमृणालवर्चसः परिस्फुरत्कुण्डलमौलिमालिनः राजिष्णुभिर्यः परितो विराजते लसद्विमानावलिभिर्महात्मनां विद्योतमानः प्रमदोतमाद्युभिः सविद्युदभ्रावलिभिर्यतान्नभः श्रीर्यत्र रूपिण्युरुगाय पादयोः करोति मानं बहुधा विभूतिभिः प्रेङ्खं श्रिताया कुसुमाकरानुगैर्विगीयमाना प्रियकर्म गायति तदर्श तत्राखिलसात्वतां पतिं श्रियः पतिं यज्ञपतिं जगत्पतिं सुनन्दनन्दप्रबलार्हनादिभिः स्वपार्षदमुख्यैः परिसेवितं विभुं भृत्यप्रसादाभिमुखं दृगासवं प्रसन्नहासारुणलोचनाननं किरीटिनं कुण्डलिनं चतुर्भुजं पीताम्बरं वक्षसि लक्षितं श्रिया अद्यर्हणीयासनमास्थितं परं कृतं चतुष्षोडशपञ्चशक्तिभिः युक्तं भगैस्वैरितरत्र चाध्रुवैः स्वयेव धामन् रममानमीश्वरं दद्दर्शनाह्लादपरिप्लुतान्तरो हृष्यत्तनुप्रेमभराश्रुलोचनः ननाम पादाम्बुजमस्य विश्वश्रुत्
यत्पारमहंस्येन पताधिगम्यते तं प्रीयमानं समुपस्थितं तदा प्रजाविसर्गे निजशासनार्हणं बभाष ईषत्स्मितशोचिषा गिरा प्रियः प्रियं प्रीतमनाकरे स्पृशन् श्रीभगवानुवाच त्वयाहं दोषितः सम्यक् वेदगर्भसिसृक्षया चिरं भृतेन तपसा दुष्तोषः कूटयोगिनां वरं वरय भद्रं ते वरेशं माभिवाञ्छितं ब्रह्मं श्रेयः परिश्रामः पुंसो मद्धर्षणावधिः मनीषितानुभावोऽयं मम लोकावलोकनं यदुपश्रुत्य रहसि च कर्तः परमं तपः प्रत्यादिष्टं मया तत्र त्वयि कर्म विमोहिते तपो मे हृदयं साक्षात् आत्माहं तपसो नघ सृजामि तपसैवेदं ग्रसामि तपसा पुनः बिभर्मि तपसा विश्वं वीर्यं मे दुश्चरं तपः ब्रह्मोवाच भगवन् सर्वभूतानाम् अध्यक्षोऽवस्थितो गुहां वेदह्यप्रतिरुद्धेन प्रज्ञानेन चिकीर्षितं तथापि नातमानस्य नाथनाथयनाथितं परावरे यथा रूपे जानीयां ते त्वरूपिणः यथात्ममाया योगेन नानाशक्त्युपबृंहितं विलुम्बन् विसृजन् गृह्णन् बिभ्रतात्मानमात्मना क्रीडस्य मोघसङ्कल्प ऊर्णनाभैर्यतोर्नुते तथा तद्विषयां देहि मनीषां मयि माधव भगवच्चिक्षितमहं करवाणि ह्यतन्त्रितः नेहमानः प्रजासर्गं पद्येयं यदनुग्रहात् यावत् सकासक्युरिवेशते कृतः प्रजाविसर्गे विभजामि भोजनम् अविक्लवस्ते परिकर्मणि स्थितो मामे समुन्नद्धमदो जमानिनः श्रीभगवानुवाच ज्ञानं परमगुह्यं मे यद्विज्ञानसमन्वितं सरहस्यं तदङ्गं च गृहानगतितं मया यावानहं यथा भावो यद्रूपगुणकर्मकः तथैव तत्त्वविज्ञानम् अस्तु ते मदनुग्रहात् अहमेवासमेवाग्रे नान्यत् सदसत्परं पश्चादघं यदेतश्च यो वसिष्येत सोऽस्म्यहम् ऋतेर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथा तमः यथा महान्ति भूतानि भूतेषुश्चावचेष्वनु प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् एतावदेव जिज्ञासं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा एतन्मतं समातिष्ठ परमेन समाधिना भवान् कल्पविकल्पेषु न विमुह्यति कर्हि चेत् श्रीशुक उवाच सम्प्रतिष्यैवमजनो जनानां परमेष्ठिनं पश्यतस्तस्य तद्रूपम् आत्मनोऽन्यरुणद्धरिः अन्तर्हितेन्द्रियार्थाय हरये विहिताञ्जलिः सर्वभूतमयो विश्वं ससर्जेतं स पूर्ववत् प्रजापतेर्धर्मपतिः एकदा नियमान्यमान् भद्रं प्रजानाम् अन्विच्छन् आदिष्ठत् स्वार्थकाम्यया तं नारदः प्रियतमो रिक्ताधानाम् अनुव्रतः शुश्रूषमानशीलेन प्रश्रयेण दमेन च मायां विविदिशन् विष्णोर्मायेशस्य महामुनिः महाभागवतो राजन् पितरं पर्यतोषयत् तुष्टं निशाम्य पितरं लोकानां प्रपितामहं देवर्षिः परिपप्रच्छ भवान् यन्मानुपृच्छति
तस्माइदं भागवतं पुराणं दशलक्षणं प्रोक्तं भगवता प्राह प्रीतः पुत्राय भूतकृत् नारदः प्राह मुनये सरस्वत्यास्तटे नृप ध्यायते ब्रह्म परमं व्यासायामित तेजसे यदुताहं त्वया पृष्टो वैराजात् पुरुषादितं यथासि तदुपाख्यास्ये प्रश्नानन्यांश्च कृत्स्नशः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे नवमोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।